नमस्कारः मित्राणि, सर्वेभ्यः नवरात्रस्य द्वितीयदिनस्य शुभाशयाः। अद्य भक्तजनाः देवीं ब्रह्मचारिणीं पूजयन्ति, प्रार्थयन्ति। ब्रह्मचारिणी देवी ज्ञानस्य प्रतीकं श्वेतवर्णस्य वस्त्रं धृतवती अस्ति। देव्याः दक्षिणहस्ते अक्षमाला अस्ति, तथा वामहस्ते जलपूर्णकमण्डलु अस्ति। पर्वतराज हिमवन्तस्य पुत्री पार्वती देवी महादेवं शिवं परिणयितुं ब्रह्मचारिणीरूपेण तपमाचरति। अतः विवाहाकाङ्क्षिणः ब्रह्मचारिणीदेवीं पूजयन्ति चेत् शीघ्रमेव विवाहः भविष्यति, तथा च वैवाहिकजीवनं सुखकरं सुन्दरम् अपि भविष्यति। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलु देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।